य च नमो बृहते सत्त्वनिकीयते च नमो वृद्धाय च समृद्धि च नमो विद्याय च प्रथमाय च नमः आशवे नमः आसवे च धीराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्व्याय च वस्मन्याय च नमो नदेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पारजाय च नमो मध्याय च पादभ्याय च नमो जगद्याय च बुद्ध्याय च नमः सोभ्याय नमः सोभ्याय च प्रतिसूर्याय च नमो जाम्याय च क्षेम्याय च नमः सुखभाग्याय च भासन्याय च नमः पूर्वजाय च खल्म्याय च नमो वन्याय नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशु क्षीणाय च सूरताय च नमः सूराय च भवेदिने च नमो बिल्मने नमो बिल्मने च कभाजिने च नमो परिमळे च वरुदीजे च नमः श्रुताय च श्रुताधेनाय च नमो दिव्याय च हन्याय च नमो धिष्णवे नमो धिष्णवे च पुरुषाय च नमो निकिङ्गणे चेकुदिमते च नमः छेडे केयुवायुचिदिने च नमः स्वायुधाय च सुरवर्णे च नमः विस्त्राय च पत्न्याय च नमः काश्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो नदेयाय च वैसन्त्याय च नमः कुप्याय नमः कुप्याय च वस्याय च नमो वीर्याय च तप्याय च नमो व्यग्राय च विद्याय च नमो वर्ग्याय च वर्ग्याय च नमो वद्याय नमो वद्याय च रेक्म्याय च नमो वस्तुभ्याय च वास्तुपाय च नमः च रुद्राय च नत्राम्याय च रुडाय च नमः शङ्गवे नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवदाय च दूरेवदाय च नमो अग्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तराय नमः सम्भवाय च मयोधुर्भवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिविताराय च नमः प्रज्याय च वाज्याय च नमः प्रतरणाय चोतरणाय च नमः स्थिताय च कूर्व्याय च नमः सत्याय च फेन्याय च नमः दिगत्याय नमः दिगत्याय च प्रवहज्याय च नमः दिग्गुंसिद्याय चक्रायणाय च नमः कापटिने च पुलिस्यते च नमः हिरण्याय